కార్తీక మాసంలో తులసీస్తోత్రం రోజూ చదవండి ఓం జగద్త్రీ నమస్తుభ్యం విష్ణుశ్చ ప్రియవల్లభే యతో బ్రహ్మాదయుదేవా సృష్టిస్థితిణి నమస్ నమస్తులసి కళ్యాణి నమో విష్ణు ప్రియే శుభే నమో మోక్షప్రదేదేవి नमः सम्पत्प्रदायिके तुलसी पातु मानित्यं सर्वा सर्वदा कीर्तिता वापि स्मृतापि पवित्रयतिमानवं नमामि शिरसा देवीं तुलसीं विलसत्तमम् या दृष्ट्वा पापिनो मर्त्या मुत्स्यन्ते सर्वकिल्बिषात् रक्षितं सर्वं जगदे कच्छराचरं या विनिर्कन्ति पापानि दृष्ट्वा वा पापिभिर्निरैः नमस्तुलस्यतितरा यस्त्ये भद्या बलिं कलौ कलयन्ति सुखं सर्वं स्त्रियो वैस्यास्ततः परे तुलस्यानापरं किञ्चद्धैवतं जगतीतले यया पवित्रितो लोको विष्णुसङ्गेन वैष्णवः तुलस्या पल्लवं विष्णो शिरस्यारोपितं कलौ आरोपयति सर्वाणि श्रेयांसि वरमस्तके तुलस्यां सकलदेवा वसन्ति सततः यतः अतस्तामर्चये लोके सर्वां देवान् समर्चयन् नमस्तुलसि सर्वज्ञे पुरुषोत्तमवल्लभे पाहि मां सर्वपापेभ्यः सर्वसम्पत्प्रदायिके फलश्रुति इति स्तोत्रं पुरा गीतं पुण्डरीकेण धीमता विष्णुमच्चयतां नित्यं शोभनैःस्तुलसीदळ